श्रीविष्णु अष्टोत्तरशतनाम स्तोत्रम् अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत्। विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धु रादिदेवोदिते स्तुतः। पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितोरस्को नरो नारायणो हरिः। हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः। रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः। धर्मेशो धरणीनाथो ध्येयो धर्मभृतांवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित्सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकीवल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो ह्यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभुः हयग्रीवो जितरिपु रूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः सृष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौख्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात्। अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत्। विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धु रादिदेवोदिते स्तुतः। पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितोरस्को नरो नारायणो हरिः। हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः। रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतांवरः
सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिहा जानकी वल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो ह्यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभुः हयग्रीवो जितरिपु रूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः सृष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौख्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात् अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत् विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धु रादिदेवोदिते स्तुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारि विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितोरस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतांवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिहा जानकी वल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो ह्यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभुः हयग्रीवो जितरिपु रूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः सृष्टा
विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौख्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात् अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत् विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धु रादिदेवोदिते स्तुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारि विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतांवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित्सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकीवल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो ह्यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभुः हयग्रीवो जितरिपु रूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः सृष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौख्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात् अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत् विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धु रादिदेवोदिते स्तुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारि विश्वात्मा
कृष्णः कलिमलापः कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतांवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित्सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकी वल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो ह्यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभुः हयग्रीवो जितरिपु रूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः सृष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौख्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात् अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत् विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धु रादिदेवोदिते स्तुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारि विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतांवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित्सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकी वल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा
शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो ह्यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभुः हयग्रीवो जितरिपु रूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः सृष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौख्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात् अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत् विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धु रादिदेवोदिते स्तुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतांवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित्सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकीवल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो ह्यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभुः हयग्रीवो जितरिपु रूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः सृष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौख्यं महापातकनाशनं
प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात् अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत् विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धु रादिदेवोदिते स्तुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारि विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतांवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित्सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिहा जानकीवल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो ह्यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभुः हयग्रीवो जितरिपु रूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः सृष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौख्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात् अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत् विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धु रादिदेवोदिते स्तुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारि विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः
धर्मेशो धरणीनाथो ध्येयो धर्मभृतां वरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकी वल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो ह्यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभुः हयग्रीवो जितरिपु रूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः सृष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौख्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात् अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत् विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धो रादिदेवोदिते स्तुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारि विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतां वरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकी वल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो ह्यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभुः हयग्रीवो जितरिपु रूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः
सर्वाधारः सनातनः सौम्यः सौम्यप्रदः सृष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौख्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात् अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत् विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धु रादिदेवोदिते स्तुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारि विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतांवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित्सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिहा जानकी वल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो ह्यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभुः हयग्रीवो जितरिपु रूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः सृष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौख्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात् इति श्रीविष्णु अष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्।